प्रीत्या दैत्यः तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचित रचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमनाः दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां सदृप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमद अदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरदा भवते दातु कामेऽथतोऽयं दैत्याचार्यः तव खलु परीक्षार्थिनः प्रेरणात्तं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि प्रार्पयत्तोयपूर्वं निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैः अवृधदवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितोयैः असि च दपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैः उत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्ध्यैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् इत्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वां दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेशा। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु।
सर्वे जना सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु।